అమరావతిలో ఆంధ్ర రాష్ట్ర అమరజీవి పొట్టి శ్రీరాములు కాంస్య విగ్రహం మరియు స్మృతి వనం నిర్మాణానికి శంకుస్థాపన కార్యక్రమంలో పాల్గొన్న రాష్ట్ర విద్యాశాఖ మంత్రి నారా లోకేష్, మంత్రి నారాయణ. विश्वाक्षं विश्वशम्भवं विश्वनारायणं देवमक्षरं परमं पदं विश्वदप्तरवान् नित्यं विश्वनारायणं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपदेवते पदं विश्वस्यादेश्वरं शाश्वतं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्मतत्त्वं नारायणः परः नारायणपरो ध्याता ध्यानं नारायणः परः यज्जगः सर्वं दृश्यते श्रूयते विवा अन्तर्बहिष्कृतं सर्वं याव्य नारायणः स्थितः अनन्तमव्ययं कविगुं समुद्रेन्दं विश्वशम्भवम् पद्मकोशप्रदेकाशकं हृदयं याभ्यसोमुखो अधो नित्याभिदस्यान्तेनाभ्यामुपरितिष्ठते ज्वालमालाकुलं भाति विश्वस्यायतनं महतो चन्दनं शिलाभिस्फलं वज्राघोषदन्निभम् तस्यान्ते सुस्वर्गं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वाख्यर्विश्वतोमुखः स्वग्रभुद्विभयं तिष्ठन्नाहारभजरक्षणिः हिर्यगोर्धवधस्यायेरस्मयस्तस्य सन्तता सन्धापयति स्वं देहदापादकलमस्तकः तस्य मध्ये मन्दसिकामीयोर्ध्वाव्यवस्थितः एततो यथमध्यस्ताद्विद्युल्लेखे बभास्वरा तन्वे वेदाभासज्जनोपमा तस्याः शिखाया मध्ये परमात्माव्यवस्थितः स्वब्रह्मसुभस्सादिश्चेन्द्रसोक्षरं परमस्वरात् रूपां पुष्पं वेद परान् भजानान् पशुमान् भवति चन्द्रभावापां पुष्पं पुष्परान् भजावान् आयतनवान् भवते आयतनं वेद आयतनवान्